ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಸರ್ವ ಸಮಸ್ತ ಯೂಟ್ಯೂಬ್ ಚಾನೆಲ್ಗೆ ಸರ್ವರಿಗೂ ಪ್ರೀತಿಯ ಸ್ವಾಗತ. ಪೂರ್ವಭಾದ್ರ ನಕ್ಷತ್ರ ನಾಲ್ಕನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಅನಂತ ರೂಪೋ ನಂತ ಶ್ರೀರ್ಜಿತ ಮನ್ಯುರ್ಭಯಾಪಹ. चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः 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 चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः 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 चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः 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 चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः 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 ಚತುರಶ್ರೋ ಗಭೀರಾತ್ಮ ವಿದಿಶೋ ವ್ಯಾದಿಶೋ ದಿಶಃ. ಈ ಎಲ್ಲಾ ಶ್ಲೋಕಗಳನ್ನು ದಿನನಿತ್ಯ ಅಭ್ಯಾಸ ಮಾಡುತ್ತಾ ನಿಮ್ಮ ಬಂಧು ಬಾಂಧವರೊಂದಿಗೆ ಈ ವಿಡಿಯೋನ ಹಂಚಿಕೊಳ್ಳಿ. ಈ ವಿಡಿಯೋನ ನೋಡ್ತಾ ಇರುವಂತ ಎಲ್ಲರೂ ದಯವಿಟ್ಟು ಲೈಕ್ ಮಾಡಿ, ಶೇರ್ ಮಾಡಿ, ಕಮೆಂಟ್ ಮಾಡಿ. ಹೊಸದಾಗಿ ನೋಡ್ತಾ ಇದ್ರೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ ನ ಮಾಡ್ಕೊಳ್ಳಿ. ಧನ್ಯವಾದಗಳು. ನಮಸ್ಕಾರ. ಸರ್ವೇ ಜನಾಃ ಸುಖಿನೋ ಭವಂತು. ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು.